नमस्काराः। इतः पूर्वं भवन्तो राम, कवि, भानु, पितृ, लता, मति, नदी, धेनु, वधू, फल, वारी, मधु, मरुत्, मनस इत्यादीनां शब्दानां रूपाणि ज्ञातवन्तः। मन्येऽहं यत् भवद्भिः अभ्यासोऽपि सम्यक् कृतः स्यादेव। अत्र इदानीं सर्वनाम शब्दानां रूपाणि वयं ज्ञास्यामः। तत्र सर्व, विश्व, उभ, उभय प्रभृतयः शब्दाः सर्वनामसंज्ञकाः भवन्ति इति भवन्तो जानन्ति एव। सर्वनाम शब्दानां रूपाणि प्रायः अर्थात् अस्मद् युष्मदौ एतौ द्वौ शब्दौ विहाय सर्वेषामपि त्रिष्वपि लिङ्गेषु भवन्ति। अत्र अस्माभिः सर्व, तत्, एतद्, यद्, इदम्, अस्मत्, युष्मत् शब्दानां रूपाणि ज्ञास्यन्ते। सर्वशब्दः अयं शब्दः त्रिष्वपि लिङ्गेषु प्रयुज्यते। अस्य पुल्लिङ्गरूपाणि पश्यामः। सर्वः, सर्वौ, सर्वे, सर्वं, सर्वौ, सर्वान्, सर्वेण, सर्वाभ्यां, सर्वैः, सर्वस्मै, सर्वाभ्यां, सर्वेभ्यः, सर्वस्मात्, सर्वाभ्यां, सर्वेभ्यः, सर्वस्य, सर्वयोः, सर्वेषां, सर्वस्मिन्, सर्वयोः, सर्वेषु, हे सर्व, हे सर्वौ, हे सर्वे। एवमेव विश्वशब्दस्य, समशब्दस्य, सीमशब्दस्य च रूपाणि भवन्ति। अर्थात् अकारान्ताः यावन्तोऽपि सर्वनामसंज्ञकाः शब्दाः सन्ति तेषां समेषां पुल्लिङ्गे रूपाणि सर्ववत् भवन्ति। यथा विश्वः, विश्वौ, विश्वे, विश्वं, विश्वौ, विश्वान्, समः, समौ, समे, समं, समौ, समान, समेन, समाभ्यां, समैः। इत्थं सर्वनामशब्दानाम् अभ्यासः पुल्लिङ्गे कर्तव्यः। विशेषेण ध्यातव्यः प्रथमा बहुवचने सर्वे इति रूपं जातमस्ति, चतुर्थ्यां सर्वस्मै इति, पंचम्यां सर्वस्मात् इति, षष्ठी बहुवचने सर्वेषाम् इति, सप्तम्यां सर्वस्मिन् इति। अन्यत् रूपं तु रामशब्दवत् एव वर्तते। अतः एतेषां रूपाणां कण्ठस्थीकरणं भवद्भिः विधातव्यम्। अस्य सर्वशब्दस्य स्त्रीलिङ्गे रूपाणि पश्यन्तु। स्त्रीलिङ्गे रूपाणि भवन्ति सर्वा, सर्वे, सर्वाः, सर्वां, सर्वे, सर्वाः, सर्वया, सर्वाभ्यां, सर्वाभिः, सर्वस्यै, सर्वाभ्यां, सर्वाभ्यः, सर्वस्याः, सर्वाभ्यां, सर्वाभ्यः, सर्वस्याः, सर्वयोः, सर्वासां, सर्वस्यां, सर्वयोः, सर्वासु। हे सर्वे, हे सर्वे, हे सर्वाः। अर्थात् चतुर्थेकवचने सर्वस्य इति रूपं, पंचमेकवचने सर्वस्याः इति रूपं, षष्ठेकवचने सर्वस्याः इति रूपं, बहुवचने सर्वासाम् इति रूपं, सप्तम्यां सर्वस्याम् इति रूपं पृथक् भवति। अन्यत् सर्वं तु लता शब्दवत् एव वर्तते। यथा सर्वशब्दस्वरूपाणि भवन्ति तथैव विश्व, सम, सीम, उभय प्रभृतीनां सर्वेषां सर्वनामशब्दानां रूपाणि भवद्भिः ज्ञेयानि। यथा समा, समे, समाः, समां, समे, समाः, समया, समाभ्यां, समाभिः, समस्यै, समाभ्यां, समाभ्यः, समस्याः, समाभ्यां, समाभ्यः, समस्याः, समयोः, समासां, समस्यां, समयोः, समासु। हे समे, हे समे, हे समाः। अत्र सम शब्दः सर्वपर्यायवाची वर्तते। इदमपि ध्यातव्यम्। यतोहि तुल्यपर्यायवाचकः यः सम शब्दः वर्तते सः सर्वनामसंज्ञको न भवति। तस्य तु
समानमिति रूपं भवति, किन्तु सर्वपर्यायवाची यः समशब्दः वर्तते स एव सर्वनामसंज्ञकः अस्ति, तस्य रूपाणि सर्वशब्दवत् भवन्ति। नपुंसकलिङ्गे सर्वं सर्वे सर्वाणि, सर्वं सर्वे सर्वाणि, सर्वेण सर्वाभ्यां सर्वैः, सर्वस्मै सर्वाभ्यां सर्वेभ्यः, सर्वस्मात् सर्वाभ्यां सर्वेभ्यः, सर्वस्य सर्वयोः सर्वेषां, सर्वस्मिन् सर्वयोः सर्वेषु, हे सर्व हे सर्वे हे सर्वाणि। एवमेव विश्वशब्दस्य विश्वं विश्वे विश्वानि, विश्वं विश्वे विश्वानि, विश्वेन विश्वाभ्यां विश्वैः, विश्वस्मै विश्वाभ्यां विश्वेभ्यः, विश्वस्मात् विश्वाभ्यां विश्वेभ्यः, विश्वस्य विश्वयोः विश्वेषां, विश्वस्मिन् विश्वयोः विश्वेषु, हे विश्व हे विश्वे हे विश्वानि। सम शब्दस्य समं समे समानि, समं समे समानि, समेन समाभ्यां समैः, समस्मै समाभ्यां समेभ्यः, समस्मात् समाभ्यां समेभ्यः, समस्य समयोः समेषां, समस्मिन् समयोः समेषु, हे सम हे समे हे समानि। अर्थात पुल्लिंगवत् प्रायः रूपाणि सन्ति, केवलं प्रथमायां द्वितीयायां च विभक्तौ भिन्नानि रूपाणि भवन्ति नपुंसकलिङ्गे, अवशिष्टानि रूपाणि तु पुल्लिंगवत् बोद्धव्यानि। अत्र भवद्भिः ध्यातव्यं यत् सर्वनाम संज्ञक शब्दानां संबोधनं प्रायः न भवति, अतः अग्रे अस्माभिः संबोधनपदं न लिख्यते, यतोहि प्रायः प्रयोगो न भवति इति कृत्वा। इदानीं तत् इति शब्दस्य रूपाणि पुल्लिङ्गे पश्यामः। सः तौ ते, तं तौ तान्, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्मिन् तयोः तेषु इति रूपं भवति। अस्य तत् शब्दस्य स्त्रीलिङ्गे रूपाणि पश्यन्तु भवन्तः। सा ते ताः, तां ते ताः, तया ताभ्यां ताभिः, तस्यै ताभ्यां ताभ्यः, तस्याः ताभ्यां ताभ्यः, तस्याः तयोः तासां, तस्यां तयोः तासु इति। तदशब्दस्य इदानीं नपुंसकलिङ्गे रूपाणि पश्यन्तु भवन्तः। तत् ते तानि, तत् ते तानि, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्मिन् तयोः तेषु इति। इदानीम् एतत् इति शब्दस्य रूपाणि वयं पश्यामः। पुल्लिङ्गे अस्य रूपाणि भवन्ति एषः, एतौ, एते, एतं, एतौ, एतान्, एतेन, एताभ्यां, एतैः, एतस्मै, एताभ्यां, एतेभ्यः, एतस्मात्, एताभ्यां, एतेभ्यः, एतस्य, एतयोः, एतेषां, एतस्मिन्, एतयोः, एतेषु इति। अत्र भवद्भिः ध्यातव्यं यत् अन्वादेशः किञ्चित् कार्यं विधातुम् उपात्तस्य कार्यान्तरं विधातुं पुनः उपादानम् अन्वादेशः कथ्यते। यदा अन्वादेशः भवति तदा
एतत् शब्दस्य इदम् इति शब्दस्य च द्वितीयायां विभक्तौ तृतीयैकवचने षष्ठी सप्तम्योः द्विवचने च एन इत्यादेशः भवति। तेन द्वितीयायाम् एनम् एनौ एनान् इत्यपि रूपं भवति। एनेन एनयोः एनयोः इमानि अपि रूपाणि भवन्ति, किन्तु एतानि रूपाणि अन्वादेशे एव भवन्ति। यथा अनेन व्याकरणम् अधीतम्, एनं न्यायं पाठय। अर्थात् अत्र व्याकरणम् अनेन अधीतम् इति पूर्वम् उपात्तं, पुनः न्यायस्य अध्ययनाय तस्य उपादानं क्रियते, अतः अत्र अन्वादेशः अस्ति। तर्हि अत्र प्रयोगः भवति यत् अनेन व्याकरणम् अधीतम्, एनं न्यायं पाठय। एते समागताः, अतः अन्वादेशे एव इमानि रूपाणि भवन्ति, अन्यत्र इमानि रूपाणि न भवन्ति। स्त्रीलिङ्गे रूपाणि पश्यामः वयम्। एतद् इति शब्दस्य स्त्रीलिङ्गे एषा एते एताः, एताम् अन्वादेशे एनाम्, एते अन्वादेशे एने, एताः अन्वादेशे एनाः। तृतीयायाम् एतया अन्वादेशे तु एनया, एताभ्याम् एताभिः, एतस्यै एताभ्याम् एताभ्यः, एतस्याः एताभ्याम् एताभ्यः, एतस्याः एतयोः अन्वादेशे एनयोः, एतासाम् एतस्याम् एतयोः एनयोः एतासु। एवं रूपाणि भवन्ति स्त्रीलिङ्गे। नपुंसकलिङ्गे एतत् शब्दस्य रूपाणि भवन्ति एतत् एते एतानि, एतत् एते एतानि, एतेन एताभ्याम् एतैः, एतस्मै एताभ्याम् एतेभ्यः, एतस्मात् एताभ्याम् एतेभ्यः, एतस्य एतयोः एतेषाम्, एतस्मिन् एतयोः एतेषु। किन्तु यदा अन्वादेशः भवति तदा एनत् एने एनानि, एनेन एनयोः एनयोः इमानि रूपाणि बोधव्यानि। अतः परं यत् इति शब्दस्य रूपाणि वयं पश्यामः। अस्य रूपाणि पुल्लिङ्गे भवन्ति यः यौ ये, यं यौ यान्, येन याभ्यां यैः, यस्मै याभ्यां येभ्यः, यस्मात् याभ्यां येभ्यः, यस्य ययोः येषां, यस्मिन् ययोः येषु इति। यत् शब्दस्य स्त्रीलिङ्गे रूपाणि भवन्ति या ये याः, यां ये याः, यया याभ्यां याभिः, यस्यै याभ्यां याभ्यः, यस्याः याभ्यां याभ्यः, यस्याः ययोः यासां, यस्यां ययोः यासु इति। यत् शब्दस्य नपुंसकलिङ्गे रूपाणि भवन्ति यत् ये यानि, यत् ये यानि, येन याभ्यां यैः, यस्मै याभ्यां येभ्यः, यस्मात् याभ्यां येभ्यः, यस्य ययोः येषां, यस्मिन् ययोः येषु। एवमेव महत्पूर्णः सर्वनाम शब्दः अस्ति किम् इति। अस्यापि त्रिष्वपि लिङ्गेषु रूपाणि भवन्ति। पुल्लिङ्गे किं शब्दस्य रूपं भवति कः कौ के, कं कौ कान्, केन काभ्यां कैः, कस्मै काभ्यां केभ्यः, कस्मात् काभ्यां केभ्यः, कस्य कयोः केषां, कस्मिन् कयोः केषु। किं शब्दस्य
स्त्रीलिंगे रूपाणि भवन्ति का, के, काः, काम, के, काः, कया, काभ्यां, काभिः, कस्यै, काभ्यां, काभ्यः, कस्याः, काभ्यां, काभ्यः, कस्याः, कयोः, कासां, कस्यां, कस्यां, कयोः, कासु इति। नपुंसकलिंगे किं शब्दस्वरूपाणि भवन्ति किं, के, कानि, किं, के, कानि, केन, काभ्यां, कैः, कस्मै, काभ्यां, केभ्यः, कस्मात्, काभ्यां, केभ्यः, कस्य, कयोः, केषां, कस्मिन्, कयोः, केषु। एतेषां सर्वेषां रूपाणाम् अभ्यासः भवद्भिः कर्तव्यः। वाक्यानि च निर्मातव्यानि, तेषु वाक्येषु सम्यक् प्रयोगो विधातव्यः। इदं शब्दस्य रूपाणि वयं पश्यामः। इदं शब्दः अपि त्रिलिङ्गः वर्तते। अस्य पुल्लिङ्गरूपाणि भवन्तः पश्यन्तु। अयम्, इमौ, इमे, इमम्, इमौ, इमान्, अनेन, आभ्याम्, एभिः, अस्मै, आभ्याम्, एभ्यः, अस्मात्, आभ्याम्, एभ्यः, अस्य, अनयोः, येषाम्, अस्मिन्, अनयोः, येषु इति। यदा अन्वादेशः भवति तदा द्वितीयायाम् एनम्, एनौ, एनान् इति रूपाणि भवन्ति। तृतीयैकवचने एनेन इति रूपं भवति। षष्ठीद्विवचने, सप्तमीद्विवचने च एनयोः इति रूपं भवति इति ध्यातव्यम्। इदानीम् इदं शब्दस्य स्त्रीलिङ्गरूपाणि पश्यन्तु भवन्तः। स्त्रीलिङ्गे रूपाणि भवन्ति इयम्, इमे, इमाः, इमाम्, इमे, इमाः, अनया, आभ्याम्, आभिः, अस्यै, आभ्याम्, आभ्यः, अस्याः, आभ्याम्, आभ्यः, अस्याः, अनयोः, आसाम्, अस्याम्, अनयोः, आसु। यदा अन्वादेशः भवति तदा द्वितीयायाम् एनाम्, एने, एनाः, तृतीयैकवचने एनया, षष्ठीद्विवचने एनयोः, सप्तमीद्विवचने एनयोः इमानि रूपाणि अपि भवन्ति इति बोद्धव्यम्। इदं शब्दस्य नपुंसकलिङ्गे रूपाणि पश्यन्तु। इदम्, इमे, इमानि, इदम्, इमे, इमानि, अनेन, आभ्याम्, एभिः, अस्मै, आभ्याम्, एभ्यः, अस्मात्, आभ्याम्, एभ्यः, अस्य, अनयोः, येषाम्, अस्मिन्, अनयोः, येषु इति। किन्तु यदा अन्वादेशः भवति तदा नपुंसकलिङ्गे द्वितीयाविभक्तौ एनत्, एने, एनानि इत्यपि रूपाणि भवन्ति। किञ्च तृतीयैकवचने एनेन इति रूपं भवति। अन्वादेशे षष्ठीद्विवचने, सप्तमीद्विवचने च एनयोः इति रूपं भवति। इदं ध्यातव्यं भवद्भिः। अतः परम् अस्मत् इति शब्दस्य रूपाणि पश्यन्तु। अस्य रूपं भवति अहम्, आवाम्, वयम्, माम्, आवाम्, अस्मान्, मया, आवाभ्याम्, अस्माभिः, मह्यम्, आवाभ्याम्, अस्मभ्यं, मत्, आवाभ्याम्, अस्मत्, मम, आवयोः, अस्माकं, मयि, आवयोः, अस्मासु। अत्र भवता ध्यातव्यमस्ति यत् अस्मद् इति शब्दस्य, युष्मत् इति शब्दस्य च त्रिष्वपि लिङ्गेषु रूपाणि तुल्यानि एव भवन्ति। लिङ्कृतः कश्चन अत्र भेदः न भवति। किञ्च
अत्र द्वितीयमपि रूपम् अत्र भवद्भिः दृश्यते। माम् इत्यस्य स्थाने मा इत्यपि रूपं भवति। आवाम् इत्यस्य स्थाने नौ इत्यपि रूपं भवति। अस्मान् इत्यस्य स्थाने नः इत्यमपि रूपं भवति। एवमेव चतुर्थ्यां मह्यम् इत्यस्य स्थाने मे इत्यपि रूपं भवति। आवाभ्याम् इत्यस्य स्थाने नौ इत्यपि रूपं भवति। अस्मभ्यम् इत्यस्य स्थाने नः इत्यपि रूपं भवति। एवमेव षष्ठ्यां मे नौ नः इमान्यपि रूपाणि भवन्ति। किन्तु इमानि रूपाणि सर्वत्र न भवन्ति। यदा पदात् अनन्तरम् अस्मत् शब्दः आयाति तदा एव, यदा पदात् अनन्तरम् एव आयाति अस्मत् शब्दः तदैव मा नौ नः इत्यादीनि रूपाणि भवन्ति। अन्यथा आदौ एतेषां प्रयोगः न भवति। अथ च श्लोकस्य पादस्य आदौ अपि मा नौ नः मे नौ नः इत्यादीनां प्रयोगो न भवति। पदात् अनन्तरम् एव प्रयोगः भवति। किञ्च अन्वादेशे तु मह्यम् इत्यस्य स्थाने मे नौ नः एतेषामेव प्रयोगः भवति। अनन्वादेशे विकल्पः वर्तते। किन्तु अन्वादेशेपि चकारादि शब्दानां योगे मे इत्यादयः आदेशाः न भवन्ति। अतः एतद्विषये भवद्भिः सम्यक् अभ्यासः करणीयः यत् कुत्र मह्यम् इति प्रयोक्तव्यं, कुत्र मे इति प्रयोक्तव्यम् इति। यथा रामः मह्यं पुस्तकं ददातु इति वाक्यं शुद्धम् अस्ति, एवमेव रामः मे पुस्तकं ददातु इति शुद्धम् अस्ति। किन्तु मे रामः पुस्तकं ददातु इति शुभनं नास्ति, साधु नास्ति। यतोहि मे इत्यस्य प्रयोगः आदौ न भवति, मध्ये भवति, अन्ते वा भवति। अन्वादेशे तु एतेषां प्रयोगः एव भवति। किन्तु अनन्वादेशे भवताम् इच्छा मह्यम् इत्यस्यापि प्रयोगः कर्तुं शक्यते, मे इत्यस्यापि प्रयोगः कर्तुं शक्यते, नः इत्यस्यापि प्रयोगः कर्तुं शक्यते, अस्मभ्यम् अस्माकम् इत्यादीनाम् अपि प्रयोगः कर्तुं शक्यते। किन्तु मे नौ नः इत्यादीनां प्रयोगः आदौ न भवेत् इति ध्यातव्यम्। अथ च इदानीं युष्मत् शब्दस्वरूपाणि वयं पश्यामः। अयमपि शब्दः पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे वा समानरूपः एव। अस्यापि रूपभेदः लिङ्गभेदे न भवति। अस्य रूपाणि भवन्तः पश्यन्तु। त्वं, युवां, यूयं, त्वां, युवां, युष्मान्, त्वया, युवाभ्यां, युष्माभिः, तुभ्यं, युवाभ्यां, युष्मभ्यं, त्वत्, युवाभ्यां, युष्मत्, तव, युवयोः, युष्माकं, त्वयि, युवयोः, युष्मासु इति। किन्तु यदा पदात् अनन्तरं भवति तदा त्वाम् इत्यस्य स्थाने त्वा इत्यपि प्रयोगः भवति। युवाम् इत्यस्य स्थाने वाम् इत्यपि रूपं भवति। युष्मान् इत्यस्य स्थाने वः इत्यपि रूपं भवति। एवमेव चतुर्थ्यां तुभ्यम् इत्यस्य स्थाने ते इत्यपि रूपं भवति। युवाभ्याम् इत्यस्य स्थाने वाम् इत्यपि रूपं भवति। युष्मभ्यम् इत्यस्य स्थाने वः इत्यपि रूपं भवति। षष्ठ्याम् अपि विभक्तौ तव इत्यस्य स्थाने ते इत्यपि रूपं भवति। युवयोः इत्यस्य स्थाने वाम् इत्यपि रूपं भवति। युष्माकम् इत्यस्य स्थाने वः इत्यपि रूपं भवति। किन्तु प्रयोगविषये भवद्भिः ध्यातव्यं। कस्यचित् अपि शब्दस्य वाक्यस्य आदौ त्वा वां वः अथवा ते वां वः इत्यादीनां प्रयोगः न भवति। वाक्यमध्ये एव प्रयोगः भवति अथवा अन्ते एव प्रयोगः भवति। आदौ प्रयोगः न भवति। किञ्च अन्वादेशे तु एतेषां नित्यः प्रयोगः भवति। किन्तु अनन्वादेशे वैकल्पिकः प्रयोगः। भवताम् इच्छा, भवन्तः तुभ्यम् इत्यस्य प्रयोगं कुर्वन्तु अथवा ते इत्यस्य प्रयोगं कुर्वन्तु, तत्र किमपि बाधकं नास्ति। किन्तु
आदौ वाक्यस्य आदौ ते इत्यस्य प्रयोगः न कर्तव्यः। अर्थात भगवते तुभ्यं नमः इति वाक्यं शुद्धम् अस्ति, भगवते ते नमः इति वाक्यं शुद्धम् अस्ति। एवमेव तुभ्यं भगवते नमः इत्यपि शुद्धम् अस्ति, किन्तु ते भगवते नमः इति वाक्यं शुद्धं नास्ति। यतोहि ते शब्दस्य प्रयोगः भवद्भिः वाक्यस्य आदौ कृतः। आदौ प्रयोगो न भवति, मध्ये अन्ते वा प्रयोगः भवति। एतद्विषये भवद्भिः ध्यानं दातव्यं, सम्यक् अभ्यासः करणीयः। इत्थम् एते सर्वनाम शब्दाः सन्ति। इत्थम् अस्मिन् पाठे सर्व, तत्, एतद्, यद्, इदम्, अस्मद्, युष्मत् शब्दानां रूपाणि भवन्तो ज्ञातवन्तः। अन्ये अपि सर्वनाम शब्दाः सन्ति, येषु एते प्रमुखाः आसन्। अतः एतेषां रूपाणां प्रदर्शनम् अध्यापनं च अस्माभिः अत्र कृतं। भवद्भिः येषां सम्यक् अभ्यासः करणीयः। अत्र सामान्यतः सुबन्तपदानि भवद्भिः ज्ञातानि। एतैः पदैः वाक्यानां निर्माणं भविष्यति। वाक्यनिर्माणं कथं भवति एतद्विषयेपि भवन्तः पठिष्यन्ति। अतः वाक्यनिर्माणात् प्राक् शब्दानां रूपाणि तु आवश्यकानि वर्तन्ते। अतः प्रमुखशब्दानां रूपाणि अस्माभिः अत्र प्रस्तुतानि। एतेषाम् अभ्यासः करणीयः। अवशिष्टानामपि शब्दानां सम्यक् अभ्यासः करणीयः। तथा च वाक्यस्य निर्माणम् अस्माभिः करिष्यते। इदानीम् अतः परम् अस्माभिः तिङन्तपदानि पठिष्यन्ते। यतोहि सुबन्तपदानि अस्माभिः ज्ञातानि, तिङन्तपदानि ज्ञास्यन्ते। अनन्तरम् उभयेषां मेलनेन वाक्यानां निर्माणं भविष्यति। अतः अत्र तावत् अत्रैव विरम्यते। धन्यवादः।